हरि ओं नमो नमः। एतत् पूर्वम् अस्माभिः केन्द्रीयप्रवृत्तिमापनानि कानि इति ज्ञातम्, एवं च मध्यमानम् इति विषयपि पठितम्। अद्य वयं मध्याङ्कविषये पठामः। मध्याङ्कः कः, तस्य सम्प्रत्ययः कथं मध्याङ्कस्य गणना सांख्यिक्यां भवति तस्मिन् विषये जानीमः। वस्तुतः मध्याङ्कः कस्यचित् प्रदत्तस्य मध्यस्थं मूलं भवति। सामान्यतया कापि संख्या भवति, संख्याः भवन्ति। संख्यासु या संख्या मध्ये पतति सा संख्या एव मध्यस्थ भवति। अतः सामान्यरूपेण मध्याङ्कः इति नाम्नैव इदं स्पष्टं यस्मात् ऊर्ध्वम् अधश्च समानरूपेण संख्या भवति। अधुना एकं सामान्य उदाहरणेन अस्माभिः मध्याङ्कस्य ज्ञानं क्रियते। अत्र पश्यन्तु 1 2 3 4 5 6 7 8 9 12 13 एवं लिखितम् अस्ति। अत्र संख्याः सन्ति। संख्यासु अधुना अत्र 11 संख्या सन्ति। 11 संख्यासु मध्ये या संख्या आयाति इत्युक्ते ऊर्ध्वम् अधः समानसंख्या भवति। अधुना 11 सामान्यरूपेण 5, अत्र 5 यदि ऊर्ध्वं 5 संख्या, अधः यदि 5 संख्या भवति, मध्ये या संख्या भवति सा संख्या एव मध्यस्थमूलं भवति इति सामान्यतया भवति। किन्तु अत्र मध्याङ्कस्य गणना अस्माभिः द्विधा कर्तुं शक्यते। एकं तु अवर्गितप्रदत्तांशः यदि भवति तस्य गणना, एवं वर्गितदत्तांशस्य इत्युक्ते अनग्रुप्ड डाटा, ग्रुप्ड डाटा एवं रूपेण द्विधा विभाजनं भवति। सामान्यरूपेण यः दत्तांशः लभ्यते उभयथा लभ्यते। अतः तस्य मध्याङ्कस्य गणना अस्माभिः कथं कर्तुं शक्यते इत्युक्ते अवर्गितप्रदत्तांशस्य मध्याङ्कगणनं नितरां सरलं भवति। अवर्गितप्रदत्तांशः आरोहक्रमेण अवरोहक्रमेण वा व्यवस्थाप्यते चेत् साक्षात् मध्यस्थं मूल्यमेव मध्याङ्कः भवति। अतः मध्यस्थं मूल्यं कथमसंख्याकम् इति ज्ञातुं n+2 इति सूत्रं सामान्यरूपेण। n इत्युक्ते यावन्त्यः संख्या भवन्ति ततः प्लस् एकं करणीयम्, अनन्तरं डिवैडेड् बै 2। एतत् सूत्रं प्रयुज्य अस्माभिः मध्यस्थमूल्यं निष्कासयितुं शक्यते। किन्तु अत्र एकम् अस्ति, मध्याङ्कः कः इति अत्र अनेन सूत्रेण न प्राप्यते, किन्तु मध्याङ्कः कुत्र वर्तते इति सरलतया ज्ञातुं शक्यते। अनेन विषमसंख्याके प्रदत्तांशे मध्याङ्कस्य स्थानं साक्षात् ज्ञायते। अधुना 11 संख्या सन्ति, विषमसंख्याः सन्ति। अतः अत्र साक्षात् इयं संख्या एव भवति षट् इति मध्यस्थमूलं वा मध्याङ्कः इति वक्तुं शक्यते। किन्तु समसंख्यकाः यदि भवन्ति, 10 यदि भवति, तर्हि तत्र कथं भवति? तर्हि मध्यस्थयोः द्वयोः मूल्ययोः मध्यमानमेव तस्य प्रदत्तांशस्य मध्याङ्कः भवति इति भवति। तत्र द्वयोः मूल्ययोः मध्यमानं यद् भवति तद् भवति। अधुना उदाहरणेन ज्ञातुं शक्यते।
यथा अधुना पश्यन्तु एकादश सप्तदश 23 14 18 22 27 16 11 10 29 एवम् अस्ति। अधुना अत्र संख्याः अवरोहक्रमेण सन्ति, अतः अधुना आरोहक्रमेण स्थापनीयं। यथा अत्र 10 प्रथमसंख्या भवति, अतः 10। यदि एका संख्या असकृत् अत्र भवति तर्हि तथैव सा संख्या लेखनीया। एकादश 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 संख्या द्विवारम् अस्ति, अतः एकादश एकादशः, अनन्तरं 14 16 17 18 एवं रूपेण आरोहक्रमेण संस्थापनीयम्। अनन्तरं तत् सूत्रम् एतदस्ति यत् तत् सूत्रं अनेनैव सूत्रेण तस्य मध्याङ्कं निष्कासनीयम्। यन् इत्युक्ते अधुना अत्र कति संख्या सन्ति इत्युक्ते एकादश संख्या सन्ति, अतः एकादशः + 1 / 2 षट् भवति। अतः सम्प्रति आरोहक्रमेण षष्ठसंख्या का इति द्रष्टव्या। अधुना आरोहक्रमेण अस्माभिः स्थापितं वर्तते, अतः 1 2 3 4 5 6, अत्र 17 इति षष्ठस्थाने पतति, अतः 17 इति मध्याङ्कः भवति। एतत्तु विषमसंख्या इति एकादश इति विषमसंख्या अस्ति, अतः सामान्यतया अनेनैव सूत्रेण भवति। किन्तु यदि समसंख्यकाः भवन्ति तदेकम् उदाहरणं पश्यामः। यदि समसंख्यकाः भवन्ति तत्र कथं निष्कासनीयम् इत्युक्ते अधुना एतद् पश्यन्तु। अत्र संख्या सन्ति 15 17 8 9 11 14 16 15 13 21 29 20 65 इति संख्या सन्ति। अत्र किं भवति इत्युक्ते अत्र या संख्याः सन्ति एषा संख्या समसंख्या सन्ति, इत्युक्ते 14 संख्या सन्ति। नियमः सा भवति, प्रथमम् आरोहक्रमेण संस्थापनीयं, तदनन्तरम् अनेनैव सूत्रेण निष्कासनीयं। किन्तु अत्र किं भवति इत्युक्ते 14 संख्या एन् इत्युक्ते 14 भवति, 14 + 1 / 2 7.5 भवति। एतद् अनन्तरम् एव तद् भवति। अत्र आरोहक्रमेण सप्तमसंख्या पञ्चमसंख्या च का इति द्रष्टव्यम्। अधुना 14 इति भवति सप्तम तत्र 7.5 15 इति भवति सप्तमसंख्या, अनन्तरं 14 इति भवति पञ्चमसंख्या। अतः 7.5 इत्युक्ते 7 मध्ये या संख्या आयाति, अनन्तरं 5 मध्ये या संख्या अस्ति तयोः मेलनं कर्तव्यम्। अनन्तरं पुनः 2 इत्यनेन यदि डिवैड् क्रियते तर्हि 14.5 आगच्छति। 14.5 अत्रैव पतति, अतः 14.5 इति अस्य मध्याङ्कः भवति। एतत्तु तत्र सरलतया इत्युक्ते तत्र विशिष्टं किम् इत्युक्ते यदि विषमसंख्या भवति तत्र मध्याङ्कं तु साक्षातं भवति। यदि समसंख्या भवन्ति, यदि पायिण्ट् मध्ये आयाति प्रथमं मध्यस्थं मूल्यं, तर्हि तत्र पायिण्ट् मध्ये 2 संख्या भवतः, अतः तत्र संख्या द्वयस्य मूल्यं निर्धारणं करणीयं, पुनः तत्र योगं कृत्वा 2 इत्यनेन डिवैड् कृत्वा पुनः करणीयम्।
पुनः अत्र किञ्चित् पश्यामः यत्र वर्गीकृत दत्तांश भवति इत्युक्ते ग्रुप्ड डाटा भवति ग्रुप डाटा इत्युक्ते 50 to 60 70 to 80 एवं रूपेण दत्तांश भवति तस्य मध्याङ्कगणना कथं भवति इत्युक्ते एतत् सूत्रम् एव उपकरोति अनेनैव सूत्रेण अस्माभिः मध्याङ्कस्य गणनां कर्तुं शक्यते L plus n by 2 minus CF into CI divided by F अत्र L इत्युक्ते किम् L इत्यस्य को अर्थः इत्युक्ते मध्याङ्कवर्गस्य न्यूनतमसीमा मध्याङ्कवर्गः कः इत्युक्ते यस्मिन् वर्गे अर्धं सञ्चितावृत्तयः भवन्ति सः वर्गः मध्याङ्कवर्गः भवति अनन्तरं F इत्युक्ते आवृत्तिः तु जानीमः अत्र F द्वयम् अस्ति इत्युक्ते एक F इत्युक्ते एकस्य अर्थः भवति मध्याङ्कवर्गपर्यन्तं सञ्चितावृत्तिः अनन्तरं CI इत्युक्ते क्लास् इण्टर्वल् वर्गस्य आकारः तत्तु मध्यमान पठनसमये अस्माभिः ज्ञातम् अतः प्रथमं किं कर्तव्यम् इत्युक्ते प्रथमं दत्तांशानां सञ्चितावृत्तिः गणनीया सञ्चितावृत्ति गणनाय सर्वकनिष्ठ वर्गावृत्तिः तस्यैव वर्गस्य सञ्चितावृत्तित्वेन लेखनीया परं परस्मिन् वर्गे पूर्ववर्गावृत्तीनां योजनेन सह तद्वर्गस्य आवृत्तिः सञ्चितावृत्तिः भवति द्वितीय सोपाने किं भवति n/2 इत्यस्य मानं ज्ञातव्यम् n इत्युक्ते तत्र छात्राणां संख्या का भवति तस्य भाग करणीय तस्य मानं ज्ञातव्यं यस्मिन् वर्गे अर्धं सञ्चितावृत्तयः भवन्ति सः वर्गः मध्याङ्कवर्गः इति अधुना सूत्रेण ज्ञातुं शक्यते यथा मध्याङ्कवर्गस्य निम्नतमसीमाम् अभिज्ञाय L मानत्वेन लेखनीयं मध्याङ्कवर्गस्य आकारं CI मानत्वेन लेखनीयं मध्याङ्कवर्गावृत्तिं F मानत्वेन लेखनीयं मध्यमानवर्गात् पूर्वतनवर्गस्य सञ्चितावृत्तयः याश्च n/2 तः न्यूना स्युः तत् CF मानत्वेन लेखनीयम् अधुना पश्यतु अत्र सरलतया लिखितम् अस्ति n तु 60 इत्युक्ते छात्राणां संख्या इति ज्ञातं n/2 इत्युक्ते 60 डिवाइडेड बाय 2 30 आगच्छति अधुना यत्र एतद् आगतम् अस्ति n/2 तः न्यूना भवति तद् भवति CF मानत्वेन लेखनीयम् अनन्तरं F इति 20 अत्र F मध्ये बह्व्यः संख्याः प्रदत्ताः भवन्ति किन्तु अधिक आवृत्तिः कुत्र अस्ति इत्युक्ते अत्र अतः F भवति 20 CF भवति इत्युक्ते अत्र सरलं किम् इत्युक्ते यत्र F इत्यस्य मानं यस्य स्वीक्रियते तत् सम्मुखे या संख्या भवति 36 अस्ति तस्य अधः या संख्या भवति सः सर्वदा CF मध्ये भवति एतत् सरलं यदा F इत्यस्य मानं यत्र कुत्रापि स्वीकुर्मः तत् सम्मुखे या संख्या भवति तस्य अधः संख्यां सर्वदा CF त्वेन स्वीक्रियते अधुना सूत्रेण संस्थापनीयम् MD इति मध्याङ्कस्य सरलरूपं भवति इत्युक्ते आङ्ग्लभाषायां शार्ट् फार्म् मध्ये लिख्यते अतः L 49.5 इति किमर्थम् इत्युक्ते अधुना पश्यतु F इत्यस्य मूल्यं 20 इति अस्माभिः स्वीकृतम् अत्र CI मध्ये द्रष्टव्यं 50 to 59 इति भवति अतः आरम्भसंख्या अनन्तरं तस्य अधः या संख्या भवति तत् अनया मध्ये यत् भवति इत्युक्ते 49 to 50 मध्ये 49.5 इति भवति L इति भवति अनन्तरं n/2 इति अस्माभिः पूर्वं निष्कासितमस्ति तत् 30
CF अपि निष्कासितम् अस्ति 16 इण्टु CI इत्युक्ते 90 to 99, 80 to 89, 70 to 79 अत्र कति संख्या सन्ति इत्युक्ते 10 एव भवन्ति। अनन्तरम् एफ् अस्माभिः पूर्वं निष्कासितं 20 इति जातम्। अधुना 49.5 प्लस 30 माइनस 16 यत् आगच्छति डिवाइडेड बाय 20 यदि क्रियते तर्हि 0.7 आगच्छति पुनः इण्टु 10 अनन्तरं 49.5 प्लस 0.7 इण्टु 10 7 आगच्छति आहत्य 56.5 इति भवति। अतः इयं या संख्या अस्ति 56.5 तद् भवति मध्याङ्कः। अतः सामान्यरूपेण एतत् अत्र तु कठिनं किमपि नास्ति, केवलम् एतद् निष्कासनीयं भवति। एतत् यदि सरलतया ज्ञानं भवति तर्हि मध्याङ्कस्य गणना वर्गीकृत दत्तांशस्य गणना कर्तुं शक्यते। यतोहि सर्वदा अस्माकं कृते दत्तांशः अवर्गीकृत दत्तांशरूपेण न उपलभ्यते। यदा तत्र बहवः छात्राः कक्षायां भवन्ति तत्र यदि बहवः तेषु बहुषु छात्रेषु निश्चितरूपेण वक्तुं न शक्यते कति छात्राः एषा संख्या तत्र आपतति इति तदानीम् अस्माभिः विभाजनं क्रियते, क्लास इंटरवल स्थाप्यते। अतः वर्गीकृत दत्तांशरूपेण परिवर्तनं क्रियते। तदानीमेव अनेनैव सरलसूत्रेण मध्याङ्कः निष्कासयितुं शक्यते। अतः अहं चिन्तयामि अत्र सामान्यतया मध्याङ्कविषये भवतां ज्ञानं जातम् इत्युक्ते इतोपि पुस्तकं दृष्ट्वा यदि भवन्तः तत्र उदाहरणानि पश्यन्ति तर्हि सरलतया भवतां बोधः भवितुम् अर्हति। धन्यवादः।